अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वान्दीप्त हुताशवक्त्रम् स्वतेजसा विश्वमिदन्तपन्तम् अनादि न दीर्घ दि ह्रस्व मध्याम आघात या दीर्घ मध्यान्तमनन्त मध्यान्तमनन्त वीर्यं वि वी दीर्घ अनादि मध्यान्तमनन्त वीर्यम् अनन्त ई शब्द बा मात्र दीर्घ अनन्त शशि सूर्य नेत्रम् शशि सूर्य सुदीर्घ नेत्रम् नेदीर्घबन्धु आघात मन चरणोडोण पश्यामित्वा दीप्त हुताशवस्त्रम् पश्यामित्वा दीप्त दिदीर्घबन्धु दी आघात दीप्त हुताश वक्त्रं वक्त्रम्, वक्त्रम् स्वतेजसा सा दीर्घ विश्वमिदन् विमेले मेले आघत विश्वमिदन्तपन्तम् नोडोण पूर्ति श्लोक मूलगीतय प्रकार अनादिमध्यान्तमनन्त तबाहुं शशिसूर्यनेत्रम् पश्यामि त्वान्दीप्त स्वतेजसा विश्वमिदन्तपन्तम् द्यावापृथिव्योरिदमन्तरम् हि व्याप्तन्त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुब्रन्तवेदल् लोकत्रयं प्रव्यथितं महात्मन् द्यावा वा पृथिव्यो द्या श्लोक प्रारम्भ आक्ता द्या संयुक्तक्षरद द्यावा ए द्याव दीर्घ पृथिव्यो थि मेले वदु आघातः पृथिव्यो ऋदमन्तरं हि चरणदखुनिगे हि पृथिव्यो ऋदमन्तरं हि व्याप्तं त्वयैकेन दिशश्च सर्वाः व्याप्तन् त्वयैकेन दिशश्च श मेले आहत दिशश्च सर्वाः दृष्ट्वाद्भुतं रूपमुग्रन्तवेदल् दृष्ट्वाद्भुतं दृष्ट्वा दृ नन्तर अर्धषट्कोंश दृश् मुन्देट्वा ट अधिक वा सेरि ट्व्वाद्भुतम् रूपमुग्रन् ಮೂಮೇಲೆ ಆಘಾತ ರೂಪ ತವೇದಲ್ ಇಲ್ಲಿ ಅನುಸ್ವಾರದ ಉಚ್ಚಾರಣೆ ನಾಸಿಕ ಲ ಬರಬೇಕು ದೃಷ್ಟು ರೂಪ ತವೇದಲ್ ಲೋಕತ್ರ ಪ್ರವ್ಯಥಿತ ಮಹಾತ್ಮನ್ ಲೋಕತ್ರ ಕತ್ರಯಂ ಕ ಮೇಲೆ ತದ್ವಾಘಾತ ಲೋಕತ್ರ ಪ್ರವ್ಯಥಿತ महात्मन् नोडोण पूर्तिश्लोक मूलगीतय प्रकार द्यावापृथिव्योरिदमन्तरं हि व्याप्तन्त्वयैकेन दिशश्च सर्वाः दृष्ट्वाद्भुतम् रूपमुग्रन्तवेदल्लो कत्रयम् प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्घाविशन्ति केचिद् प्राञ्जलयो गृणन्ति स्वस्तीत्युक्त्वा महर्षि सिद्धसङ्घास्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः अमी हि त्वां सुरसङ्घा विशन्ति अमी मी दीर्घ हि त्वां हि मेले आघात अमी हि त्वां सुरसङ्घा सुरसङ्घा घा महाप्राण दीर्घ विशन्ति ಚರಣದ ಕೊನೆಗೆ ರಸ್ವತಿ ನಂತರ ಅರ್ಧದಕಾರ ಇದೆ ಕೇಚಿತ್ ಭೀತಾಫ್ ಭೀ ತ ಎರಡು ದೀರ್ಘ ಭೀ ಮಹಾಪ್ರಾಣ ದೀರ್ಘ ದೀರ್ಘ ವಿಸರ್ಗದ ಉಚ್ಚಾರಣೆ భీత ప్రాంజల స్వస్తి స్వస్తితయక్ అంత ఇలా ఏనైనా గమని స్వస్తి తుక్ స్వస్తి దీర్ఘ స్వస్తి ముందేక్ ತ್ಯಕ್ತ್ವ ಅಂತ ಈ ಮೊದಲು ಬಂದಿದೆ ಅದೇ ರೀತಿ ಇಲ್ಲಿ ತ್ಯುಕ್ತ್ವ ಅಂತ ಇದೆ ಸ್ವಸ್ತಿ ಮಹರ್ಷಿ ಸಿದ್ಧ ಸಂಘಾಸ್ ಮಹರ್ಷಿ ಸಿದ್ಧ ಸಿ ಮೇಲೆ ಆಘಾತ ಸಿದ್ಧ ಸಂಘಾಸ್ ಘಾ ಮಹಾಪ್ರಾಣ ದೀರ್ಘ ವಿಸರ್ಗದ ಉಚ್ಚಾರಣೆ ಅರ್ಧಸ ರೀತಿ ಸ್ವಸ್ತಿ ಮಹರ್ಷಿ ಸಿದ್ಧ ಸ್ತುವಂತಿ ಶಬ್ದದಲ್ಲಿ ಮೂರು ಅಕ್ಷರಗಳು ರಸ್ವ ವ ಮತ್ತೆ ತಿ ಮೇಲೆ ಆಘಾತ ಸ್ತುತಿ ಭಿಫ್ ತಿ ಅಲ್ಪ ಪ್ರಾಣ ನಂತರ ಭಿ ಮಹಾಪ್ರಾಣ ಬಂದಿದೆ पुष्कलाभिः पुमेले आघात पुष्कि लादिर्घ भी, ला भी महाप्राण ह्रस्व विसर्गद उच्चारणे हि बरे पुष्कलाभिः नोडोणा पूर्ति श्लोक मूलगीत प्रकार मीहित्वां सुरसङ्घाविशन्ति केचिद्भीताः प्राञ्जलयो गृणन्ति स्वस्ति इत्युक्त्वा महर्षिसिद्धसङ्घास्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः